व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे सुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। वर्णानामर्थसङ्खानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ। पुराण प्रज्ञा प्रतिष्ठान द्वारा आयोजित ब्रह्मवैवर्त पुराण स्वाध्याय शिबिरे सर्वेषां उपस्थितानां विदुषां चरणारविन्देषु भूयांसि वन्दनानि कृत्वा अयं यः भागः 10 अध्यायात्मकः अस्ति। 81तः 90तमाध्यायपर्यन्तं प्रायः सर्वे संलग्नाः सन्ति अस्मिन् वृन्दे। ते प्रायः देवभाषायाः ज्ञातारः सन्ति इति कृत्वा नास्ति काचित् शङ्का। अतः सर्वेषां समक्षम् 81तमाध्यायस्य प्रारम्भः क्रियते। तावदहं मन्ये 10 भगवान् श्रीकृष्णः वक्ता अस्ति। एवं नन्दरायः, नन्दराजः, ब्रजराजः इति बहूनि नामानि दत्तानि सन्ति। स श्रोता वर्तते, वयमपि श्रोतारः भूत्वा एतस्य रसस्य आस्वादनं कुर्मः। प्रारम्भः भगवान् श्रीकृष्ण द्वारा भवति। एतस्मिन्नन्तरे शुक्रः सुरश्रेणीं ददर्श सः आकाशमार्गादायान्ति रणशस्त्रास्त्रधारिणीम् पताकानां त्रिकोटिश्च शतकोटिर्महारथाः शतकोटिर्गजेन्द्राणां रथानां तच्चतुर्गुणम्। भगवान् श्रीकृष्णः कथयति, शुक्राचार्यः समागतः वर्तते। स किम् अपश्यत्? तर्हि प्रायः इन्द्रमहाराजं, कुबेरं, वरुणं, अग्निदेवं, पवनदेवं, दिवाकरं, भगवन्तम्, ईशानं, महादेवम्, आदित्यान्, वसुन्, रुद्रान्, सिद्धगन्धर्व किन्नरान् एवं मुनीनां समुदायम् अपश्यत्। स केवलं मुनीनां समुदायः न, किन्तु देवसेना समन्वितम् एतत् सर्वं विद्यते इति कृत्वा सर्वेपि स्वकीयेषु वाहनेषु आरुह्य समागताः सन्ति। तान् शुक्राचार्यः पश्यति स्म। अयं प्रसङ्गः रत्नमाला नदीतीरे अभवत्। इति हे व्रजराज, एतादृशी या देवसेना वर्तते तां दृष्ट्वा भगवान् शुक्राचार्यः तथापि भयं नास्ति यस्य जीवने, स निर्भयः वर्तते। अतः सर्वेपि समागताः सन्ति। सर्वेभ्यः आसनमपि दत्तं, सुखोपवेशनं यथा स्यात् तथा शुक्राचार्येण कृतम्। एवं च आशीर्वादाः अपि लब्धाः तेभ्यः। एवं बद्धाञ्जलिः, पुटाञ्जलिः भगवान् शुक्राचार्यः दैत्यगुरुः पुटाञ्जलिस्तदा त्रस्तः प्रणनाम सुरेश्वरम् रत्नसिंहासने रम्ये वासयामास भक्तिकः। भक्तिपूर्वकं रत्नसिंहासने, मनोरम्ये रत्नसिंहासने सुरेश्वरम् उपवेशयामास। एवं च तस्य पूजा कृता, तच्चरणारविन्दयोः प्रणामः कृतः। एवं
भगवान् ब्रह्मा प्रजापतिः अपि अत्र समागतः वर्तते। अतः तेषामपि स्वागतं पूजनम् अर्चनम् इत्यादिकं दैत्यगुरुणा शुक्राचार्येण यत्नपूर्वकं कृतम् अस्ति। तदनन्तरं ब्रह्मा अवदत्, शुक्र अहं निवेदयामि। चन्द्रमा दुर्मतिः वर्तते, अतः तेन चन्द्रेण किं कृतं, गुरुपत्नी तारायाः अपहरणं कृतम्। एतत् सर्वं विचार्य सर्वेपि देवाः तत्सकाशं समागताः सन्ति। अतः सर्वेषां समीपे एतस्य दुर्मतेः चन्द्रस्य वर्णनं कृतमस्ति। तथापि महादेवः रक्षां करोति। महादेवस्य मस्तके विराजते अयं चन्द्रः। एतादृशं कार्यं दुष्कृत्यं कृतं, तथापि शम्भुः किं कथयति शुक्राचार्यं प्रति, चन्द्रमानय, हे विप्र, चन्द्रमानय, चन्द्रं प्रेषयतु अत्र। अन्यथा यदि आत्मशिवम् इच्छसि, हे शुक्राचार्य, यदि आत्मकल्याणम् इच्छसि चेत् तर्हि शीघ्रमेव चन्द्रमत्र आनय, अन्यथा त्रिशूलेन पापिनः तस्य शिरः संहरिष्यति। यदि एतादृशं न कृतं स्यात् तर्हि अहं सर्वेषां संहारं करिष्यामि। अतः एवमपि चन्द्रः दुर्मतिः दुष्कार्यकर्ता वर्तते, तथापि दुर्वाससो मदंसस्य गुरुः तस्याङ्गिरा मुनिः, मद मम अंशभूतस्य दुर्वाससः मुनेः गुरुः अंगिरा मुनिः, अतः अयं गुरुपुत्रोऽपि वर्तते इति कृत्वा बृहस्पतिः तेजस्वी वर्तते। अतः प्रियशिष्येण साकमत्र समागतः अस्ति। अतः तस्य अपहरणं चन्द्रेण कृतमस्ति। अतः एतत् कार्यार्थं वयमत्र समागताः इति शुक्राचार्यः कथयति। यद् हे भगवन्, भगवन्तं शङ्करं प्रति निवेदयति शुक्राचार्यः, हे भगवन्, सुराणाम् असुराणां सर्वेषां जगतां त्वमेव शासकः भगवान्, त्वमेव रक्षकः, त्वमेव पालकः, त्वमेव संहारकः असि इति कृत्वा सर्वान् प्रति भेदभावरहितं भवतां चरितम् अस्ति, सर्वान् प्रति। अतः हे भगवन्, शम्भो क्षमस्व, हर क्रोधं च संहर, क्रोधस्य संहरणं कुरु। एवं च भवतामग्रे ब्रह्मणस्यापि हिंसया, यदि कस्यापि हिंसा भवेत् तर्हि ब्राह्मणस्य यदि हिंसा, अर्थात् चन्द्रः ब्राह्मणः अस्ति, एवं सर्वेषां ब्राह्मणानां गुरुरपि विद्यते, एवं मनसः तस्य उत्पत्तिः इति वेदेषु अस्माभिः श्रूयते, चन्द्रमा मनसो जातः। अतः ज्योतिषदृष्ट्यापि चन्द्रस्य कारणं मनसा साकं संलग्नं भवति प्रायः। यस्य मनः अस्थिरं प्रायः भवति तस्य जन्मकुण्डल्यां चन्द्रस्य स्थानम् अवलोकनीयं प्रायः। अत्र ज्योतिर्विदः अपि विराजमानाः सन्ति, ते खलु जानन्ति। एतादृशं भगवतः दैत्यगुरोः शुक्रस्य वचनं श्रुत्वा निशानाथम् अर्थात् चन्द्रं समानय शुभं भवेत्। यदि चन्द्रस्य आनयनं क्रियते चेत् तर्हि सर्वेषां कल्याणं भविष्यति। शम्भोश्चरणां भवति चकार समर्पणम्। अतः भगवतः शङ्करस्य चरणारविन्दयोः समर्पणं क्रियतां, समर्पणं कृतम्। अतः चन्द्रः पातकी वर्तते। एतादृशं बृहस्पतेः पत्न्याः तारादेव्याः अपहरणं कृतम्। अतः प्रायश्चित्तं तु करणीयं भवति। प्रायश्चित्तार्थं किं कृतं, क्षीरोदे स्नापयित्वा क्षीरसागरे स्नापनं कृतं शङ्करः प्रायश्चित्तरूपेण। एवं चन्द्रं निष्पापं ब्रह्मणा सहित शुचिं शुद्धं पवित्रम् अकरोत्। अतएव भगवान् शङ्करः चन्द्रं धारयति। निष्पापः, पूर्वं तु निष्पापः चन्द्रकृतः अपराधी वर्तते, अतः तस्य अपराधस्य क्षमापनं कर्तुं न शक्यते।
तथापि अत्र भगवान् शङ्करः अतएव महादेवो बभूव चन्द्रशेखरः मृगाङ्को लज्जितस्तत्र कलङ्की देव संसदि देवानां सभायां भगवान् शङ्करः चन्द्रशेखर जातः अर्थात् अर्धचन्द्रस्य धारणं कृतं मृगाङ्कः तस्मिन् चन्द्रमसि वर्तते इति कृत्वा लज्जितः कलङ्कयुक्तः अपि वर्तते इति कृत्वा देवानां संसदि सभायां लज्जया स्वयोगेन देहत्यागं चकार स्वकीयस्य देहस्य त्यागः कृतः तत्शरीरं क्षीरोदे ब्रह्मणा समर्पितं तद् शरीरस्य यः भागः स भागः क्षीरोदे क्षीरसागरे ब्रह्मदेवेन समर्पितः एवं च महादेव कथयति स्वस्थानं गच्छ पुत्रत्वं कुरुष्व विषयं मुदा हे वत्स चंद्र आनंदपूर्वकं त्वं निजस्थानं गच्छ अधिकारपूर्वकम् अतः तस्य स्वसुरस्य शापेन यक्ष्मारोगग्रस्तः भवान् भविष्यति इति कृत्वा भवतः यस्मात् भाद्र चतुर्थ्यां तो गुरुपत्नी क्षति कृता तस्मात् तस्मिन् दिने वत्स पापदृश्यो युगे युगे भाद्रपद मासस्य चतुर्थ्यां तिथौ तव दर्शनं न करणीयं कारणम् एतत् पापकरणात् तव दर्शनं शोभनं नास्ति एवं च अत्र अग्रिमे पंचपञ्चाशत्तमः श्लोकः प्रायः सर्वेषु पुराणेषु वा सुभाषितेषु सुभाषित रत्न भण्डागारेषु इत्यादिषु ग्रन्थेषु अपि अयं श्लोकः आगच्छति ना भुक्तं क्षीयते कर्म कल्पकोटिशतैरपि अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभम् मानवः सामान्य भवेत् वा महान् भवेत् वा देवः भवेत् वा दैत्य भवेत् या कश्चित् भवेत् किन्तु यद् कृतमस्ति तत्तु भोक्तव्यम् एव कर्मणः फलम् अभुक्त्वा कर्मणः शान्तिः कदापि न भवति अतः अवश्यमेव भोक्तव्यम् अस्मिन् जन्मनि परजन्मनि गतजन्मनि आगतेषु शतेषु जन्मसु अपि यत् किञ्चिदपि अस्माकं कर्मणां फलम् अवशिष्टं वर्तते भोक्तव्यं तत्तु अस्माभिः भोक्तव्यम् एव अतः कर्मबन्धात् यदि अस्माकं मुक्तिः कर्तव्या चेत् तर्हि कर्मफलस्य पुनः भोगः करणीयः भवति अतः देहत्यागेन एव स कर्मभोगो न नश्यति देहस्य त्यागेन कर्मभोगः कदापि नष्टः न भवति तथापि प्रायश्चित्तमाध्यमेन निस्सन्देहं निक्लेशं नष्टं भवति तर्हि हे वत्स तारायाः यद् अपहरणं कृतं तद् यत् कलङ्कादिकं लग्नमस्ति चन्द्रमण्डले तत् शृणुवाक्यमिहागच्छ तारके च पतिव्रते महादेवः तारं प्रति कथयति त्वं पतिव्रते असि अतः मम कथनं श्रूयताम् भवत्याः उदरे यस्य गर्भः वर्तते स चन्द्रस्य गर्भः अस्ति कामतो नरकं याति यावत् चंद्र दिवाकरो बलात् साध्वी न स्त्री झारेण दुष्यति यदि बलात्कारेण यदि कयापि नार्या साकम् एतादृशं दुष्कृत्यं कृतं स्यात् तर्हि वा परपुरुषस्य सङ्गः कृतः स्यात् तर्हि सा नारी नरकवासिनी भवति उवाच तारा ब्रह्माणं गर्भं चन्द्रस्य सस्मितं ममोदरे यः गर्भः अस्ति स तु चन्द्रस्य वर्तते सहस्रदेवताः सर्वाः शम्भुश्च मुनिशङ्ककाः सर्वेपि मुनयः हास्यं चक्रुः भगवान् शङ्करोऽपि तथैव अतः ददौ तारं च गुरवे बृहस्पतये गुरवे तारं पुनः ददौ हे व्रजेश्वर हे व्रजनाथ बृहस्पतिर्योगेऽहं गृहीत्वा च पतिव्रतां स बुधः जातः चन्द्रस्य पुत्रः बुधः अतः सः बृहस्पतिः स्वकीयां पत्नीं तारां नीत्वा स्वगृहं प्रति अगच्छत् अत्रैव यजशोकं सदानंद गृहं ब्रज ब्रजेश्वर हे नंदराज हे नंदराय भवानपि व्रजधाम प्रति मम माता तथा गोप्यः याः तत्र सन्ति गोप्यः तत्प्रसङ्गम् अनुलक्ष्य शोकस्य त्यागं कृत्वा भवानपि अग्रे गच्छतु इति अत्र
अध्यायस्य समापनम्। व्यशीतितमे अध्याये अस्माकं निद्रावस्थायां दुःस्वप्नाः समागच्छन्ति, अपशकुनानि भवन्ति इति अस्माकं विचारधारा प्रवर्तते। तेषां शमनं कया रीत्या भवेत्, तेषां शान्तिः कया रीत्या भवेत्, कस्य दुःस्वप्नस्य कः परिणामः, किञ्च फलं भवति, प्रायः अयं विषयः सर्वेषु पुराणेषु आगच्छति। प्रायः नन्दः कथयति, श्रुतं सर्वं महाभाग, दुःस्वप्नं कथय प्रभो, वाच तं भगवान् श्रूयताम् इति तद्वचः। के दुःस्वप्नाः सन्ति तेषां वर्णनं तु बहुधा कृतम् अस्ति। नग्नां कृष्णां छिन्ननासां शूद्रस्य विधवां कपर्दकं तालफलं दृष्ट्वा शोकम् अवाप्नुयात् मानवः। स्वप्ने रुष्टं ब्राह्मणं ब्राह्मणीं कोपसंयुतां यदि क्रोधयुक्तां ब्राह्मणीं यः कश्चित् पश्यति चेत् तर्हि विपत्तिः तस्य जीवने समागच्छति। लक्ष्मीर्याति गृहात् ध्रुवम्, वनपुष्पं रक्तपुष्पम् इत्यादिकं सर्वं वर्णितमस्ति। अग्रे गत्वा कृष्णाम्बरधरां नारीं कृष्णमाल्यानुलेपनाम् उपगूहति यः स्वप्ने तस्य मृत्युर्भविष्यति। कृष्णाम्बरधरां कृष्णवस्त्र विभूषितां काञ्चन नारीं कश्चन मानवः स्वप्ने पश्यति चेत् कृष्णमाल्यानुलेपनं, कृष्णमाल्या माल्यार्पणम् एवं तस्य अनुलेपनम् इत्यादिकं यः गूढरूपेण स्वप्ने पश्यति चेत् तर्हि तस्य मरणं निश्चितं भवति। कश्चन स्वप्ने मृतवत्सं मुण्डं मृगस्य च नरस्य च इत्यादिकं पश्यति। कश्चन रथं खरोष्टसंयुक्तम् एकाकी यः अधिरोहयेत्, एकाकी एव खरस्य उपरि उष्टस्य उपरि यदि अधिरोहणं कृत्वा गच्छति चेत् तत्रापि जागर्ति मृत्युरेव न संशयः। एतानि लक्षणानि निकटे अस्माकं मृत्यु वर्तते तत् प्रदर्शयति। अग्रे च श्मशानं शुष्ककाठं तृणानि लोहमेव च शमीं च किञ्चित् कृष्णास्त्वं दृष्ट्वा दुःखं भवेत् लभेत् ध्रुवम्। एतादृशं दुःस्वप्नं दृष्ट्वा तस्य मानवस्य जीवने दुःखमागच्छति। अग्रे अंधकारं महाघोरं कृष्णं पुष्पं तन्माल्यम् इत्यादिकं वर्णितमस्ति। अग्रे गत्वा छिन्नं वापि कबन्धं वा, मस्तकरहितं कबन्धं छिन्नं कर्तितं केनचित् तादृशं विकृतं मुक्तकेशिनं यथा कंसस्य दर्शनम् अस्माभिः क्रियते दशमस्कन्धे, एतादृशमेव दुःस्वप्नं तस्य जीवने आगतम् आसीत्। क्षिप्रं नृत्यं च कुर्वन्तं दृष्ट्वा मृत्युं लभेत नरः। एतादृशं दृश्यते चेत् तर्हि तस्य मृत्युः निकटे वर्तते। मृता वापि कृष्णा म्लेच्छा भयानका उपगुहति यं स्वप्ने तस्य मृत्युर्विनिश्चितम्। एतानि लक्षणानि अस्माकं मरणं निकटे अस्ति तत्सर्वं प्रदर्शयति। गृहं पतन्तं शैलं वा धूमकेतुं बलात् गृह्णाति दुष्टश्छत्रं च यस्य मस्तकात् पितृनाशो भवेत् तस्य गुरोर्वापि नृपस्य च। बलात् गृह्णाति दुष्टच्छत्रं च यस्य मस्तकात्, स्वप्ने यदि कश्चन स्वप्नद्रष्टा शीरसः बलात्कारेण छत्रं यदा मस्तके छत्रं भवति तत् छत्रं यदि केनचित् अपह्रियते दूरीक्रियते तदानीं तस्य पिता वा गुरुः वा नृपः वा तस्य नाशः अवश्यमेव भवति। यदि मस्तके मुकुटं वर्तते वा छत्रं वर्तते यदि तद् दूरीक्रियते तादृशम् अवलोक्यते चेत् तदानीं पितुः गुरुः वा नृपस्य तस्य नाशः भवति। अग्रे गत्वा एतत् तु दुःस्वप्नानां वर्णनं, किन्तु दुःस्वप्ननाशार्थं दुःस्वप्न प्रायश्चित्तार्थं तस्य शमनार्थं किं करणीयं तद्विषये त्रयश्चत्वारिंशत्तमे श्लोके सहस्रधा तपेद्यो हि भक्तिनं मधुसूदनं निष्पापो हि भवेत् सोऽपि सुस्वप्नः सुस्वप्नो भवेत्। तत्पूर्वं रक्तचन्दनकाष्ठानि घृताक्तानि जुहोति यः, रक्तचन्दनकाष्ठानि
कृतयुक्तानि कृत्वा यः अग्नये जुहोति अग्नौ जुहोति वा एवं गायत्री मंत्रेण सहस्रेण तेन शान्तिर्विधीयते। गायत्री जपात् एतादृशानां दुःस्वप्नानां शान्तिर्भवति। एवं यः मधुसूदनमिति जपेत् निष्पापः भवति। एवं च अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव एतन्नामाष्टकं ध्रुवम्। दुःस्वप्न शान्त्यर्थम् एतन्नामाष्टकम् अच्युतं केशवं विष्णुं हरिं सत्यम् इत्यादि भगवन्नाम जपः करणीयः। तेन शुचिः पूर्वमुखः प्राज्ञः दशकृत्वः यः जपेत् स निष्पापः भवति। एवं दुःस्वप्नः शुभवान् भवति। अग्रे च भक्त्या चेमानि नामानि दश भद्राणि यो जपेत् विष्णु नारायण कृष्णम् इत्यादि भगवतः दशनामाष्टकं यत् वर्तते तद् यदि कश्चन जपेत् तर्हि तस्य निरोगितां जप्त्वा निरोगितां व्रजेत् सः मानवः रोगमुक्तः भवति। ओम नमः शिवं दुर्गां गणपतिं कार्तिकेयं दिनेश्वरं धर्मं गंगां च तुलसीं राधां लक्ष्मीं सरस्वतीं वांछितं च लभेत् सोऽपि दुःस्वप्नः शुभवान् भवेत्। ओम नमः शिवाय वा दुर्गायाः वा गणपतेः वा कार्तिकेयस्य वा सूर्यनारायणस्य धर्मस्य गंगायाः तुलस्याः राधिकायाः लक्ष्म्याः सरस्वत्याः एतेषां पावननामानि यः पठति यः शृणोति तस्य दुःस्वप्नस्य नाशः शीघ्रमेव भवति। अन्ये अपि श्लोकाः प्रदत्ताः सन्ति। ह्रीं क्लीं पूर्वदुर्गते नाशिन्यै महामायायै स्वाहा कल्पवृक्षो हि लोकानां मन्त्रः सप्तदशाक्षरः। सप्तदशाक्षरः मन्त्रः कल्पवृक्षतुल्य अस्ति लोकानां कृते। ओम ह्रीं क्लीं पूर्वदुर्गतिनाशिन्यै महामायायै स्वाहा इति एतस्य मन्त्रस्य जपः क्रियते तदानीमपि दुःस्वप्न शान्तिर्भवति। एवमपि सिद्धिप्राप्तिरपि जायते। सिद्धमन्त्रस्तु लभते सर्वसिद्धिं च वाञ्छितम्। ओम नमो मृत्युंजयाय इति स्वाहान्तं लक्षधा जपेत्। यदि एकलक्ष जपात्मकं कर्म यदि क्रियते वा तस्य स्वाहाकारेण आहुति प्रदानं क्रियते तर्हि अपि दुःस्वप्नस्य शान्तिर्भवति। अग्रे गत्वा 83तमे अध्याये सर्वेषां चतुर्णां वर्णानां धर्मनिरूपणं सन्यासीनां वा आश्रमनिरूपणम् एवं सत्यव्रतायाः नार्याः लक्षणम् एवं च विधवायाः लक्षणम् इत्यादिकम् अस्मिन् अध्याये वर्णितम् अस्ति। पूर्वं नन्दः कथयति स्म वेदानां कारणं त्वं च ब्रह्मादीनां च पुत्रः। नंदराय कथयति हे पुत्र कृष्ण वेदानां कारणं त्वमेव ब्रह्मादीनां च सर्वं कथय भद्रं ते कं पृच्छामि त्वया विना। अहं कस्य अग्रे प्रश्नान् करोमि त्वया विना। विप्राणां यो हि धर्मः क्षत्रविद् शूद्रकर्मणां ब्राह्मण क्षत्रिय वैश्य शूद्राणां ये धर्माः तान् अपि कथय। सन्यासीनां यतीनां ये धर्माः ब्रह्मचारिणां विप्राणां विधवा नारीणां वैष्णवानां ये धर्माः तान् अपि सुखपूर्वकं कथय। श्री भगवान् कथयति संध्यापूतः सदा विप्रः कुरुते मम सेवनम् नित्यं भुङ्क्ते मत्प्रसादम् अनिवेद्य कदाचन अन्नं विष्टाजलं मूत्रं यद्विष्णोरनिवेदितं विष्णुप्रसाद भोजी च जीवन्मुक्तश्च ब्राह्मणः। यदि ब्राह्मणः संध्यावन्दनादिकं कृत्वा पवित्रः भूत्वा निरन्तरं मम सेवां करोति चेत् एवं च मम प्रसादग्रहणं कुर्यात् तैव एवं च यः मानवः मह्यम् अनिवेद्य अर्थात् निवेदनम् अकृत्वा प्रसादस्य निवेदनम् अकृत्वा यदि कश्चन भक्षणयोग्यं नास्ति अर्थात् प्रसादस्य भक्षणं करणीयम् इति अत्र नियमः प्रदत्तः अस्ति। अतः भगवते समर्पयेत् सर्वं पूर्वं तदनन्तरम् अस्माभिः प्रसादरूपेण ग्रहणं करणीयम्। एवं दक्षिणां नित्यपूजानां गुरवे च निवेदयेत् गुरूणां पोषणं नित्यं
कर्तव्यं नात्र संशयः। सर्वेषां पूजनं करणीयं विशेषरूपेण नित्यपूजां कृत्वा तत्सर्वं गुरुवे निवेदयेत्, गुरुवे समर्पणं कुर्यात्। एवं तो सर्वेषां वन्द्यानां पिता महान् गुरुः, पितुः शतगुणैर्माता, मातुः शतगुणैः देवः, मंत्रदः तंत्रदः सुराणां चतुर्गुणः, नारायणः भगवान् गुरुः प्रत्यक्ष ईश्वरः वर्तते। अतः मातुः अपि अधिकगुणश्रेष्ठः इष्टदेव, इष्टदेवात् चतुर्गुणश्रेष्ठः मन्त्रः, ततः मंत्र तंत्रदाता गुरुः, एवं अतः एव गुरुर्ब्रह्मा गुरुर्विष्णु, अतः गुरुः नारायण रूपः वर्तते। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुरेव स्वयं शिवः। वयं गुरुब्रह्मा गुरुविष्णु वदामः, एतस्य किञ्चित् परिवर्तनमत्र दृश्यते चतुर्दशे श्लोके। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुरेव स्वयं शिवः, गुरौ च सर्वदेवाश्च तिष्ठन्ति सततं मुदा। अतः गुरुदेवं समाश्रयेत्, गुरोः महिमात्र महत्या रीत्या गीतः वर्तते। गुरौ तुष्टे हरिस्तुष्टो यस्मिन् तुष्टे च देवता, गुरुः पुत्र समं स्नेहं शिष्येषु न करिष्यति। गुरु तुष्टे हरिस्तुष्ट, यदि गुरुः तुष्टः तर्हि हरिः तुष्टः। यस्मिन् तुष्टे गुरुदेवे तुष्टे सति सर्वेपि देवाः तुष्टाः भवन्ति। अतः पुत्रस्नमं स्नेहं शिष्येषु गुरुः एव करिष्यति। अतः ब्रह्मणो देवलश्च संज्ञाहीनश्च दुर्बलः, ब्राह्मणश्च दिवासायि शूद्रश्चाश्वद्रसाधान्न भोजनः, शूद्राणां शवदाही च ते च शूद्रसमाद्विजाः। अत्र के द्विजाः शूद्रतुल्याः, तेषामपि अत्र लक्षणं दत्तमस्ति। देवलः, ग्रामयाजकः, देवपूजकः, संध्याहीनः, दुर्बलः, दिवासायी, या एतादृशः ब्राह्मणः शूद्रतुल्यः वर्तते। हुङ्क्ते नैवेद्यशेषं च तत्पादोदकमेव च, हरेः पादोदकं पीत्वा तीर्थस्नायी भवेन्नरः। हरेः पादोदकं चरणोदकं पीत्वा तीर्थेषु यत् स्नानं क्रियते तस्य फलं प्रेमपूर्वकं लभते। अतः यत्नेन पूजनं तस्य तत्पादोदक सेवनं, यत्नपूर्वकं तस्य पूजनं तस्य चरणोदक सेवनं, त्रिसन्ध्यं कुरुते भक्त्या च मम पूजनम्, एकादश्यां च भुङ्क्ते च मम वै जन्मवासरे। शिवरात्रौ च हेतात श्रीरामनवमी व्रते, रामनवम्यां शिवरात्रौ एकादश्यां च, शिवरात्रि काले वा रामनवम्यां यः उपवासी भवति स जीवन मुक्तः जायते। अतः एकादश्याः व्रतं करणीयम्, ये कुर्वन्ति ते धन्यवादाः। विप्रपादोदकं पीत्वा तीर्थस्नायी भवेन्नरः, विप्रपादोदक क्लिन्ना यावत् तिष्ठति मेदि तावत् पुष्कर पात्रेषु पिबन्ति पितरो जलम्, विष्णु प्रसाद भोजी च पवित्रां कुरुते महीम्। तावत् विप्रश्चरणामृतं पेयं यथा तीर्थस्नानस्य फलं मिलति, यावन्ति दैवतानि सन्ति तानि दक्षिणस्य विप्रस्य दक्षिणे पदे इत्यपि एकः श्लोकः वर्तते। अतः विप्रोदकं विप्रचरणार्चनं कृत्वा तस्य स्वागतं करणीयम् इति भावः अस्ति। पदे पदे अश्वमेधस्य लभते निश्चितं वाञ्छितं वा फलम्, वह्निवायु समः पूतः तेजसा भास्करोपमः, तेजसा सूर्यतुल्यः भवति, पूतः भवति अग्नितुल्यः, एतादृशं वर्णितमस्ति। अतः सन्ध्यावन्दनायाः महत्त्वम् अधिकं डोंगरेजी महाराज अपि अवदन्। यः ब्राह्मणः त्रिकालसन्ध्यां करोति स यदि देवपूजां कुर्यात् तर्हि तस्य देवस्य तस्योपरि कृपा भवति। यः सन्ध्यावन्दनम् अकृत्वा यदि देवपूजां कुर्यात् तर्हि स अवदत् यद् अहं तव मुखारविन्दं द्रष्टुं नेच्छामि, गच्छ सन्ध्यां कृत्वा आगच्छ। डोंगरेजी महाराज इत्थम् अवदन्। अतः सन्ध्यावन्दनायाः विप्रस्य कृते अधिकं महत्त्वं दत्तमस्ति। पुनश्च पुरश्चरण संपर्कात् पुरुषाणां शतं शतम् एकान्तिको वैष्णवश्च पुंसां लक्ष्यं समुद्धरेत्। पुरश्चरणादिकमपि जीवने आचरणीयं भवति। तदनन्तरं
रोगिणः वंशहीनाच्च भार्याहीना तथैव च मन्त्रशिक्षिप्तात् तथा मन्त्रं च गृह्णीयात् कदाचन। विष्णुमन्त्रं न गृह्णीयात् विष्णुभक्तिविहीनतः। अत्र स्पष्टता कृता अस्ति। यदि विष्णु मंत्र न गृह्णीयात् विष्णु भक्ति विहीनतः, यदि विष्णु भक्ति विहीनः कश्चन अस्ति तर्हि विष्णु मंत्र अर्थात यस्य देवस्य मंत्रग्रहणं जपग्रहणं वा यत्किमपि अस्माभिः क्रियते वा कर्तुं शक्यते तस्य पूर्वं तस्य देवस्य भक्तः भवति। यदि शिवस्य आराधना कर्तव्या चेत् तर्हि शिवस्य भक्तः पूर्वं भवतु। यदि विष्णोः आराधना वा दुर्गायाः आराधना वा गणेशस्य आराधना करणीया चेत् तर्हि पूर्वं तस्य आराध्य देवस्य पूर्वं भक्तः भवति, तदनन्तरं तस्य मन्त्रजपस्य फलं भवति वा तत् मन्त्रजपं वा मन्त्रं ग्रहीतुं शक्यते। वयोहीनात् तथाल्पायुर्ज्ञानहीनात् अपण्डितः विद्याहीनात् भवेन्मूढो जातिहीनात् क्षयो भवेत्। यदि कश्चन अस्माकम् अल्पायुषः मानवस्य सकाशात् यदि मन्त्र अर्थात् कनिष्ठस्य सकाशात् मन्त्रग्रहणं करोति चेत् तर्हि सः अपण्डितः अर्थात् वयोवृद्धात् एव मन्त्रग्रहणं करणीयम् इत्यपि अत्र एका स्पष्टता अस्ति। किन्तु समयानुसारं परिवर्तनं भवति। एते नियमाः तस्मिन् काले एव स्युः। अधुना तु किं वर्तते, यः अल्पवयस्कः किन्तु ज्ञानी वर्तते ज्ञानी वर्तते तं देवा स्थविरं विदुः इति मनुस्मृतौ अपि प्रतिपादितमस्ति। अतः आयुः अल्पं किन्तु ज्ञानं बहु अस्ति चेत् वा चरित्रशुद्धः कश्चन मानवः वर्तते चेत् तर्हि तस्मात् सकाशादपि ग्रहीतुं समयानुसारं परिवर्तनं करणीयम् इति अत्र आशयः अस्ति। ब्राह्मणो वैष्णवः शुद्धः पक्वान्नं दातुमीश्वरः पक्वान्नं हरे दातुम् अक्षमश्चेतरो जनः। केवलं शुद्ध वैष्णवः ब्राह्मणः हरये पक्वान्नं रचयित्वा समर्पयेत्। एवं च अन्यस्य जनस्य यदि अधिकारः नास्ति चेत् तर्हि विप्रं विना अन्य कश्चन ओंकारोच्चारणाद् होमात् छालग्राम शिलार्चनात् मह्यं पक्वान्नदानाच्च विप्रादन्यो व्रजेदधः। अर्थात विप्र द्वारा एव भोजनं सिद्धं करणीयम् एवं च भगवते समर्पणं करणीयम्। यदि तेन दीक्षा गृहीता वर्तते स एव भोजनं रचयेत् एवं भोजनं परिपक्वं कृत्वा सिद्धं च कृत्वा भगवते समर्पयेत् इत्यत्र भावः वर्तते। यदि एतादृशं न क्रियते तर्हि अधः व्रजेत् अधोगामी भवति। अतः यत्किंचित् अग्रे प्रतिपादितमस्ति सूर्यग्रहणे चंद्रग्रहणे आशोचे मृतजातयोः मृतके मरणे जन्मजाते सूर्यादिग्रहण समये इत्यादि विषयेषु इत्यादि समयेषु निष्फलं तद् भवेत् कर्म उक्त्वा च नरकं व्रजेत्। एतादृशेषु कालेषु यदि भोजनं क्रियते सूर्यग्रहणे चंद्रग्रहणे एवं च आशोचे मृतके शोचे मृतशौचे मृताशौचे जन्मशौचे अशुचिना मानवस्य गृहे पाकभाण्डं परित्यजेत्। एतादृशं यदि अशुद्धः कश्चन वर्तते तस्य गृहे भोजनं न करणीयम्। एवं सूर्यग्रहणे चंद्रग्रहणे अस्माकं नियमाः सन्ति एव। अतः तस्मात् सर्वेभ्यः पातकी तात कन्या विक्रयकारकः। एतेषु सर्वेषु प्रायश्चित्त कर्मसु वा पापजन्य कर्मसु सर्वेभ्यः पातकी कन्या विक्रयकारक। कन्या विक्रयः कदापि न करोति। मूल्यं गृहीत्वा या दद्यात् स महारौरवं व्रजेत्। अधुना इयं परिपाटी अन्येषु राज्येषु वर्तते। बिहार एमपी यूपी इत्यादि राज्येषु अस्माभिः श्रुतमस्ति किञ्चित् देयम् अधिकं देयं भवति। यदि शक्तिः न स्यात् तर्हि किं भवेत्। अतः स्पष्टता कृता कन्या विक्रयकारकः तद्या सह यदि कन्याया विक्रय क्रियते तर्हि महारौरवं व्रजेत्। कुंभिपाके पच्यते पुनः तन्नाम नरके गच्छति। तस्मात् कन्यां सुपात्राय दानं कुर्यात् विचक्षणः। सुपात्राय दानं कुर्यात्। शूद्रवद् ब्राह्मणेभ्यश्च नैव तद् वंशजायते। शूद्रवद् ब्राह्मणश्चैव विप्रवैष्णवयोर्धर्मः कथितः हे व्रजेश्वर। विप्रस्य
वैष्णवानां ते धर्मः कथितः अस्ति तस्य धर्मस्य यदा क्षत्रियाणां धर्मः ब्राह्मणानां धर्मः यदुक्तं च पुराणे चतुर्भिः श्रुतिभिस्तथा चतुर्भिः श्रुतिभिः वेदैः यद् कथितमस्ति तद् वैष्णवानां चतुर्वेदानां च धर्मः पुराणोक्तं यद् वर्तते तत् पूर्वं क्षत्रियाणां धर्मः द्विजार्चनं क्षत्रियाणां तथा नारायणार्चनं राज्यानां पालनं चैव रणे निर्भयता तथा नित्यं दानं ब्राह्मणेभ्यः शरणागतरक्षणम् पुत्रतुल्यं प्रजानां च दुःखिनां परिपालनम् अथ क्षत्रियाणां परो धर्मः द्विजार्चनं नारायणार्चनं राज्यपालनं निर्भयता रणे एतादृशानि लक्षणानि प्रतिपादितानि सन्ति एवं च अग्रे गत्वा विप्राणां वैश्यानपि वाणिज्यम् ईश्वर कृषिपालने वैश्यानां धर्म वाणिज्यरक्षणं करणीयं विप्रदेवार्चनं करणीयं दानं तपस्या एवं व्रतानां सेवनं करणीयं विप्राणाम् अर्चनं नित्यं शूद्रधर्मो विधीयते विप्रदेवानां पूजनमेव शूद्राणां परमो धर्मः तत् कृषि तद्धरग्राही शूद्रचाण्डालतां व्रजेत् कृषिकामपि कृषिकार्यमपि कर्तुं शक्यते समयानुसारं यदि एतादृशाः वर्णानां धर्माः प्रतिपादिताः तदनन्तरम् आश्रमाणां धर्मः अर्थात् सन्यासीनां धर्माः दण्डग्रहणमात्रेण नरो नारायणो सन्यासीनां यो धर्मः मन्मुखाच्च श्रीयताम् हे व्रजराज दण्डग्रहणमात्रे नरो न दण्डग्रहणमात्रे नरः नारायणो भवति दण्डस्य प्रधानता अस्ति दण्डग्रहणं दण्डदानं दण्डादानम् इत्यादिकं पूर्वकर्माणि दग्ध्वा परकर्म निकृन्तनं कुरुते चिन्तयेद् मां च ध्यायाति मम मन्दिरम् अतः एतादृशः मानवः पूर्वकर्माणि दग्ध्वा पूर्वजन्मनि यानि कृतानि कर्माणि तानि दग्ध्वा पुनश्च परकर्म निकृन्तनं परेषां कर्मणां निकृन्तनं छेदनं कृत्वा कर्म समूहं दग्ध्वा यदि कुरुते चिन्तयेद् मां हि आयाति मम मन्दिरम् आयाति तर्हि सः मम लोकं प्राप्नोति सन्यासीन पदस्पर्शात् सद्यः पूता वसुन्धरा सन्यासीनां पदस्पर्शात् चरणस्पर्शात् सद्य वसुन्धरा इयं पृथ्वी पवित्रा जाता सद्य पुनन्ति तीर्थानि वैष्णवस्य यथा व्रजः व्रजलोकः गोकुलमिदा वैष्णवानां तीर्थानि पुनन्ति तीर्थानि तथैव सन्यासीनां चरणस्पर्शात् इयं वसुन्धरा पवित्रा जाता अस्ति अतः सन्यासीनां महत्त्वम् अधिकतया दृष्टमस्ति एवं च अग्रे अशुभं च शुभं वापि स्वकर्म कुरुते यदि बहिष्कृतस्वदर्भी वाप्युपहास्यश्च वै भवेत् ब्राह्मणी पतिहीनाया भवेत् निष्कामिनी सदा एकभुक्ता दिनान्ते सा भविष्यान्नरता सदा न दत्ते दिव्यवस्त्रं च गन्धद्रव्यं सुतैलकम् सजं च चन्दनं मालात्यागः करणीयः चन्दनस्य त्यागः शङ्खसिन्दूरभूषणम् इत्यादि सौभाग्यचिह्नानि विधवा नार्या याज्यानि नारायणस्य सेवां च कुरुते नहीं च किन्तु नारायणस्य सेवा नित्यमेव करणीया इत्यादि प्रतिपादितम् अग्रे च सन्यासीनामपि धर्माः प्रतिपादिताः सन्ति एवं ब्रह्मकर्म सवाजनं ततां धर्मनिरूपणम् अपि अत्र प्रदर्शितमस्ति अध्यापनम् अध्ययनं च शिष्याणां परिपालनं गुरूणां सेवनं नित्यं द्विजदेवार्चनं तथा अध्यापनम् अध्ययनं शिष्याणां परिपालनं गुरूणां सेवनं इति सतां धर्मनिरूपणं सज्जनानां कृतेपि ये धर्माः प्रतिपादिताः सन्ति तेषु पतिव्रतानां यं धर्मं तं निबोध व्रजेश्वर हे व्रजेश्वर पतिव्रतानां नारीणां यः धर्मः तं निबोध तं कथय यद् भक्ष्यं स्वामिनो नित्यं तदेवमपि योषितां न हि त्यजेत् तत्सङ्गं क्षणमेव च सुव्रता पतिव्रतानां नारीणां कृते नारायणात् परं कान्तं ध्यायते सततं सति नारायणात् परं कान्तं ध्यायते सततं परपुंसां मुखं चैव सुवेश पुरुषं परं
परपुरुषाणां दर्शनं न करोति, केवलं नारायणस्यैव ध्यानं करोति। यद् एवं च योषितां यद् धर्म वर्तते तस्य पालनम् अपि च कुर्वन्ति। सतीनां महत्त्वम् अपि अधिकतया प्रदत्तमस्ति। पृथिव्यां यानि तीर्थानि सतीपादेषु तान्यपि सतीनां पतिव्रतानां नारीणां चरणारविन्देषु यानि पृथिव्यां तीर्थानि तानि तासां चरणारविन्देषु तेजः सर्वदेवानां मुनीनां सति सूचित। मुनीनां सर्वदेवानां तेज अपि सतीषु पादारविन्देषु। तपस्विनां तपः अपि व्रतीनां यत् फलं दाने फलं यद् धातॄणां तत्सर्वं तासु सन्ततं विद्यते। अर्थात सतीनां चरणारविन्देषु सती सावित्री अत्रि अनसूया इत्यादि सत्यः याः सतीभिः सतीभिः सत्यवादिभिः सप्तभिर्धार्यते मही तत्रापि सतीभिः सत्यवादिभिः इति श्लोके आगच्छति। अतः स्वयं नारायणस्य सेवा करणीया सत्या। सती स्त्री प्रातरुत्थाय सती नारीणामपि ये धर्माः प्रतिपादिताः सन्ति तद् समयानुसारं तस्य पालनं करणीयम्। एवं ओम नमः कांताय भद्रे च शिरश्चन्द्रस्वरूपिणे नमः शांताय दान्ताय सर्वदेवाश्रयाय च नमो ब्रह्म स्वरूपाय सति प्राणपराय च नमस्याय च पूज्याय हृदाधाराय ते नमः पंच प्राणाधिदेवाय चक्षुषस्तारकाय च इति स्तोत्रस्य पाठः करणीयः। पतिश्च निर्गुणाधारो ब्रह्म रूप नमोस्तुते। समस्त भगवन् दोषं ज्ञान कृतं चेत् यद् अपराधादिकं भवति अस्माकं जीवने तद् हे भगवन् क्षन्तुम् अर्हसि। पतिव्रतानां सर्वासां स्तोत्रमेतत् एतत् पतिव्रतानां स्तोत्रमस्ति। एतस्य पाठकरणात् मानवः वा नारी महापुण्यं लभते। शृणोति सा पतिव्रता नरः अन्यः वापि नारी लभते सर्ववाञ्छितं फलं प्राप्नोति। रोगी स्यात् तर्हि रोगात् मुच्यते, बन्धनं स्यात् तर्हि बन्धनात् मुच्यते। तस्य फलमपि सम्पूर्णतया दर्शितमस्ति। अधुना अस्माकं गृहस्थानाम् अग्रिमे अध्याये 84तमे अध्याये गृहस्थानां धर्मनिरूपणं नारीणां चरित्रं चतुर्णां वर्णानामपि भक्तानां लक्षणं कर्मणां परिणामः कर्मफलम् एवं च किंचित रूपेण ब्रह्मांडस्य निरूपणमपि कृतमस्ति। अत्रापि अस्मिन् अध्याये एकः प्रसिद्धः श्लोकः समागच्छति। मुख्यरूपेण गृहस्थानां धर्मः कः अस्ति। अतिथिर्यस्य भग्नासो गृहात् प्रतिनिवर्तते स तस्मै दुष्कृतं दत्त्वा पुण्यमादाय गच्छति इति प्रसिद्धं, किन्तु अत्र परिवर्तितमस्ति। पितरस्तस्य देवाश्च वह्न्यश्च तथैव तस्य गृहस्थस्य गृहे पितरः जलपानं न कुर्वन्ति, देवाः पूजन स्वीकारं न कुर्वन्ति, अग्निनारायणः स्वयं आहुतिग्रहणं न करोति। कस्य यस्य गृहस्थस्य गृहात् अतिथिः आशाहीनः गच्छति तस्य आशा परिपूर्णा न भवति। अधुना अस्मिन् समये तु अतिथयः अपि तादृशाः आगच्छन्ति, हठं गृहीत्वा आगच्छन्ति, एतद् दीयतां तद् योग्यं नास्ति। अतः निराशाः भूत्वा यदि योग्या अपेक्षा स्यात् तर्हि गृहस्थेन परिपूरणीया, किन्तु यदि अयोग्या आशा वर्तते इच्छा वर्तते तर्हि गृहस्थेन न परिपूर्ण तस्य दोषाय न भवति। यदि अस्माकं शक्तिरेव नास्ति, शक्त्यधिकं यदि वाञ्छति चेत् तर्हि वयं केन प्रकारेण तस्य पूरणं कुर्मः। अतः निराशा प्रति गच्छन्ति गृहिणो तिथयो गृहात् त्रिघ्नैर्गोघ्नैः कृतघ्नैश्च ब्राह्मणैर्गुरुतल्पगैः तादृशी अवस्था प्रदत्ता अस्ति। निराशाः भूत्वा गच्छन्ति, किन्तु शक्त्यनुसारं यथाशक्ति दानं करणीयं। यादृशः समयः वर्तते तेन प्रकारेण तस्य अतिथेः स्वागतं करणीयम्। यदि अस्माकं गृहे अस्माकं माता नास्ति, महत्तमः सुन्दरतमः श्लोकः, यस्य माता गृहे नास्ति भार्या च पुंस्थली तथा। भार्यादि कुल्टा वर्तते, पुंस्थली वर्तते। अरण्यं तेन गन्तव्यम्, अरण्यात् दुःखदं गृहम्।
गृहम् अरण्यादपि अधिकं दुःखदं भवति। यस्य माता गृहे नास्ति, भार्या च पुंस्थली वर्तते, अतः तस्य मानवस्य जीवनम् अरण्यादपि अधिकं दुःखदायकं भवति। पतिं द्वेष्टि सदा दुष्टा, विषतुल्यं च पश्यति, ददाति तस्मै नाहारं भर्त्सनं कुरुते, पतिदेवस्य भर्त्सनं कुरुते, तिरस्कारादिकं करोति या नारी पूजितं मुनितुल्यं च सा च पापी यसी परम्। अतः गृहस्थस्य धर्मः अयं वर्तते, अर्थात् नार्या स्वपतिदेवस्य सेवनं पूजादिकं यत् सम्मानादिकं, पूजादिकम् इत्यस्य अर्थः भवति स्वागतादिकम् इति। नित्यं पूजा करणीया इति नास्ति, वचनानां परिपालनमेव पूजा अस्ति। यथाशक्ति वचनानां परिपालनं क्रियते यावत् शक्यं, सापि एकविधा पूजा वर्तते। गृहिणीनां सदाचारं श्रूयताम्, गृहिणीनां के सदाचाराः तान् अपि। गृहिणी पतिभक्ता स्यात्, देव ब्राह्मण पूजिता, देवानां ब्राह्मणानां पूजां करोति, एवं पतिधर्मस्य पालनं करोति, गृहकृत्यं च सम्यक्तया करोति। नात्वागत्य गृहं सति सुरं विप्रं पतिं नत्वा देवं नमस्करोति, विप्रं नमस्करोति, गृहकृत्यं सुनिर्वृत्य भोजयित्वा, अतिथिं भोजयित्वा, पतिं भोजयित्वा भुङ्क्ते स्वसुखीं सति। एवं तथा भोजनं कुर्यात्, अर्थात् गृहिण्या परमो धर्म प्राय एतादृशः वर्तते यत् सर्वेषां भोजन समाप्त्यनन्तरमेव स्वकीयस्य भागग्रहणं भवति, स्वकीयस्य भोजनस्य समयः भवति प्रायः। अतः मातुः अधिकतया पूजनं करणीयं, सेवनं करणीयं। मातरं पूजयेत् भक्त्या, पितुश्चाप्यधिकां तथा, मातुः परं गुरुं चैव पूजयेत् भक्तियोगतः। मातुः अपि अधिकतया पूजनं यदि गुरोः क्रियते। पिता माता गुरुर्भार्या, शिष्यः पुत्रः सदा क्षमः, अक्षमः पुत्रः, अर्थात् दिव्यांगः विकलांगः अक्षमः, अनाथा भगिनी अस्माकं स्यात् तर्हि कन्या वा कन्या नित्यं पोष्ट्या गुरुप्रिया गृहस्थेन, गुरुप्रिया गुरुदेवस्य भार्या। यदि गुरुदेवस्य उपस्थितिः नास्ति चेत् तर्हि तस्य भार्यया, यदि पुत्रादिकमपि नास्ति, तस्य वंशोऽपि नास्ति, केवलं एकाकिनीव तिष्ठति, तस्मिन्नेव समये गुरुदेवस्य भार्यायाः सेवनम् अर्थात् पोषणं करणीयं। गुरुभार्यायाः। शिष्यः पुत्रः सदा अक्षमः, यदि समर्थः नास्ति तर्हि तस्य सेवा करणीया। अग्रे एकः प्रसङ्गः अत्र समागच्छति। केदारकन्या शापेन स हि धर्मक्षयं गतः, तदा कोपेन धात्रा च कृत्या स्त्री च विनिर्मिता। कृत्या स्त्री त्रिविधा जातिर्ब्रह्मणा निर्मिता पुरा, उत्तमा प्रथमा सा च मध्यमा चाधमा व्रज। केदारकन्यायाः अर्थात् वृन्दायाः चरितम् अत्र प्रस्थापितमस्ति। सा तदा कोपेन धात्रा कृत्या स्त्री च विनिर्मिता स हि धर्मक्षयं गतः। केदारकन्या वृन्दायाः शापेन धर्मः नष्टः, क्षयं गतः इति। कृत्या स्त्री त्रिविधा जाति, सा स्त्री त्रिविधा जाता, उत्तमा मध्यमा अधमा च। उत्तमा का नारी वर्तते? पतिभक्ता, किंचित धर्म समन्विता, प्राणान्तेऽपि न कुरुते तं जारम् अयशस्करम्। जारं पतिम् उपपतिं स्वप्नेऽपि न सेवते, पूजयेत् सा यथा कान्तं। मध्यमा का? अग्रिमे श्लोके गुरुणा रक्षिता यत्नात्, जारं च न भजेत् भयात्, सा कृत्रिमा मध्यमा च, यथा किंचित पतिं व्रजेत्। सा मध्यमा नारी अस्ति। एवम् अधमा तेन हि नन्दतासां च सतीत्वमुपजायते, अधमा परमा दुष्टा अत्यंता सद्वंशजा तथा। अधर्मशीला दुश्शीला सा अधमा, दुर्मुखा, कलहान्विता, कलह प्रिया। यदा धुंधुल्या वर्णनम महात्म्ये श्रीमद्भागवतस्य पद्मपुराणान्तर्गतं महात्म्यं तत्र आगच्छति। पतिं भर्त्सयते नित्यं तिरस्करोति, चारं च उपपतिं सेवते, दुःखं ददाति कान्ताय, विषतुल्यं च पश्यति, पतिं विषतुल्यं पश्यति, सा अधमा नारी वर्तते। अग्रे गत्वा गुरुभिर्भर्त्सिता सा च रक्षिता सतेन, तथापि जारं कुरुते नापि साध्यः नृपैरपि, नास्ति तस्या प्रियं किंचित्, तस्या किंचित् प्रियं न भवति। एवं
गावस्तृणम् इवारण्ये प्रार्थयन्ति नवम नवम यथा गावः नूतनं नूतनं तृणम् इच्छन्ति गावः तथैव इयम् अधमा नारी नवम नवम पुरुषं कामयते प्रार्थयन्ति। अग्रे स्त्री जाति त्रिविधानां च कथा च कथिता मया। त्रिविधानां स्त्री जातीनां कथा मया उक्ता भवतामग्रे अधुना तस्य लक्षणं श्रूयताम्। गुणशय्यारतो भक्तो मन्नाम गृणकीर्तिषु मनो निवेशयत् त्यक्त्वा संसार सुख कारणम्। ध्यायते मत्पदाब्जं च पूजयेत् भक्तिभावतः अहेतुकिं तस्य देवाः संकल्परहितस्य च। गुणशय्यारतो भक्तः यदि एतासां नारीणां वर्णनं कृत्वा वाञ्छन्ति निश्चलां भक्तिं मदीयाम् अतुलामपि त्रिपुं विभेदो नास्त्येव सर्वजीवेषु भिन्नता। पिपासादिकं निद्रा लोभमोहादिकं रिपुं त्यक्त्वा दिवानिशं मां च ध्यायन्ते च दिगम्बराः। सर्वोत्तमाः भक्ताः के सन्ति ये ते श्रवणानन्तरं मध्यमादिभक्तानां वृत्तान्तमपि अधुना अग्रिमे श्लोकेषु कथ्यते। यमं वा यमदूतं वा स्वप्नेऽपि च न पश्यति पुरुषाणां सहस्रं च पूर्वभक्तः समुद्धरेत्। नारायणः कथयति यदि मम भक्तः कदापि यमः वा यमदूतानां वा दर्शनं न करोति स्वप्नेऽप्यमलमूर्तयः तादृशं वर्णनम् आगच्छति। मुनेश्च सुराः सन्तः किञ्चित् जानन्ति दुःखतः ध्यानामि विश्वं सर्वार्थं ब्रह्मानन्दो महेश्वरः। वेदाः वेदमाता सर्वज्ञा राधिका स्वयं सर्वज्ञा राधिका स्वयं एते जानन्ति विश्वार्थं नान्यो जानाति कश्चन। वैषम्यार्थं च सुधियः सर्वे विज्ञातुमक्षमाः नित्याकाशो यथात्मा च तथा नित्यादिशो दशः। के जानन्ति सद्धर्मं वेदाः वेदमाता गायत्री सर्वज्ञा राधिका राधिका स्वयं जानाति। एते जानन्ति विश्वार्थं विश्वस्य कल्याणं कथं भवेत् तत्सर्वम् एते जानन्ति। एवं च किं बहुना नित्याकाश यथा नित्या च प्रकृतिः विश्वगोलकः वर्तते। अतः या प्रकृति नित्या वर्तते तदनुरूपं विश्वगोलक अपि नित्यमस्ति। अतः आविर्भूता च वामाङ्गात् बाला षोडश वार्षिकी। सा सुंदरी प्रकटीभूता राधिका नामतः राधिका नाम्नी आविर्भूता च वामाङ्गात् नारायणस्य वामाङ्गात् सा बाला षोडश वार्षिकी प्रकटिता। एवं च श्वेतचंपक वर्णाभा शरच्चंद्र समप्रभा अतीव सुंदरी रामा रमणीनां परावरा राधिकया वर्णन। ईषद्धास्ति प्रसन्नास्या कोमलांगी मनोहरा इत्यादिकं वर्णनं कृतमस्ति भगवत्याः राधिकायाः। तदनन्तरं शक्तास्याः सर्वकार्येषु तेन शक्ति प्रकृति। सा राधिका परमा शक्तिः वर्तते। कथं शक्ति वर्तते? शक्ता स्यात् सर्वकार्येषु तेन शक्तिः प्रकीर्तिता। शक्ति किमर्थं प्रकीर्तिता? तस्य लक्षणं शक्ता सर्वेषु कार्येषु शक्ता समर्था अस्ति सर्वाधारा अपि अस्ति सर्वरूपा वर्तते मंगलार्हा च वर्तते इति कृत्वा सा शक्तिः वर्तते। सर्वमङ्गलदक्षा सा तेन स्यात् सर्वमङ्गला। यदा सर्वमङ्गलमाङ्गल्ये इति श्लोकः आगच्छति तत्रापि सर्वमङ्गलदक्षा सर्वमङ्गलानां सर्वेषां मङ्गलं कर्तुं दक्षा वर्तते। स्यात् सर्वमङ्गला अतः वैकुण्ठे सा महालक्ष्मीः। इयमेव शक्ति वैकुण्ठे का महालक्ष्मीः। मूर्तिभेदे सरस्वती अपि वर्तते क्वचित् महालक्ष्मी रूपेण विराजते। प्रसूय वेदान् विदिता वेदमाता गायत्री वेदानां प्रसवं कृत्वा सावित्री जाता सापि गायत्री जाता धात्री जाता जगतां धारणकर्त्री सा वर्तते। पुरा संवृत्य दुर्गं च सा दुर्गा च। दुर्गा कथं नाम जातं? दुर्गाति दुर्गेति नामकरणे पुरा संवृत्य दुर्गं दुर्गं किलो इत्यादिकं विभेद्य सा दुर्गा इति। दुर्गा दुर्गति नाशिनी
दुर्गा सप्तशत्यां तेजसः सर्वदेवानाम् आविर्भूता सर्वदेवानां तेजस आविर्भूता या भगवती द्वितीय अध्याये सप्तशत्यां द्वितीय अध्याये आगच्छति तद् अत्र वर्णितमस्ति तेजसः सर्वदेना देवानाम् आविर्भूता प्रकटिता इयं शक्तिः पुनश्च आद्या प्रकृतिः ज्ञेया आद्य प्रकृतिः वर्तते सर्वासुर विमर्दिनी सर्वेषाम् असुराणां नाशिनी सर्वानन्दा सर्वेभ्य आनन्ददायिनी सानन्दा दुःखदारिद्र्यनाशिनी शत्रूणां भयदात्री भक्तानां भयहारिणी दक्षकन्या दक्षकन्या सती हिमालय से पुत्री शैलजाते शैलजाता शैलजाता शैली प्रथमं शैलीपुत्री च शैलजाता पार्वती शैलजा पार्वती इत्यपि शक्तिरूपेण बहूनि नामानि शक्त्याः अत्र प्रदत्तानि सन्ति विविधस्वरूपेण ताः सर्वाः शक्तयः कार्यं कुर्वन्त्यः सन्ति विविधस्वरूपेण क्वचित् सरस्वतीरूपेण क्वचित् महालक्ष्मीरूपेण क्वचित् राधिका स्वरूपेण क्वचित् वेदमातृ गायत्री रूपेण क्वचित् सावित्री रूपेण गायत्री रूपेण धात्री रूपेण सर्वानंद प्रदात्री रूपेण भक्तानां भयहारिणी रूपेण बहूनि नामानि सन्ति शक्त्याः तानि सर्वाधार स्वरूपा पुनश्च उक्तं सर्वाधार स्वरूपा सा शक्तिः राधिका सा कलया सा वसुंधरा सर्वाभिः कलाभिः संपूर्णा वसुंधरा इयं पृथ्वी कलया तुलसी गंगा कलया सर्वयो योषितः सृष्टिं करोमि सृष्टेः सर्जनं करोति शक्त्या पुनः तां रासमध्यस्थां दृष्ट्वा मम क्रीडा तया सह बभूव शुचिरं तात यावद् वै ब्रह्मणः शतं ब्रह्मण शतवर्षाणि जातानि तावत् कालपर्यन्तम् अत्यद्भुतं कौतुकं महाशृङ्गारमीप्सितं तया शक्त्या रमणं कृतं ब्रह्मण शतवर्षपर्यन्तम् तयोर्द्वयोर्धर्मराशिः रासमण्डले तयोः द्वयोः राधिका कृष्णयोः तयोर्द्वयोः धर्मराशिः शुश्राव रासमण्डले तस्मान् मनोहरं जज्ञे नाम्नाकार सरोवरम् तस्मादेकः सरोवर उत्पन्नः तस्य स्वेदबिन्दुतः एकः सरोवर उत्पन्नः रासमण्डलं कुर्वतोः तयोः द्वयोः स्वेदबिन्दुतः एकः सरोवर समुत्पन्नः एवं सः जलपूर्णं पुरा सर्वं सृष्टेः शून्यं ब्रजेश्वर शृङ्गारान्ते च तस्यां च विद्याधानं मया कृतं तद्बिन्दुस्वरूपेण वेदबिन्दुरूपेण तधारगर्भं सा राधा सा शक्तिः विविधस्वरूपधारिणी सा शक्तिः गर्भं दधार यावद् ब्रह्मणः शतं पुनश्च ब्रह्मणः शतवर्षपर्यन्तम् शुश्रावसा ददन्ते च डिम्भं च परमा डिम्भम् एकं बालकम् उत्पादितवती सा शक्तिः डिम्भं डिम्भ कीलाल वाचावती एकं वाक्यम् आगच्छति डिम्भ कीलाल वाचावती अरे सर्वे पश्य डिम्भ कीलाल वाचावती इति किमस्ति अरे बालकः जलं पिबति तादृशं वदतु भवान् तर्हि सर्वेषां ज्ञानं भवेत् तादृशानां ज्ञानमपि न डिम्भ कीलाल वाचावती अरे डिम्भं परमाद्भुतं डिम्भं शुश्राव चुकोप देवी तं दृष्ट्वा तं डिम्भं दृष्ट्वा देवी चुकोप रुरोध विशसाद दुःखिता जाता रोदनं कृतवती पादेन प्रेरया भास तमधो विश्वगोतम अधः विश्वगोलके पादेन प्रक्षेपयाम स पपात जले तात सा तद् डिम्भरूपेण जले पपात सर्वाधारः महान् विराट स्वरूपेण पुनः एतस्याः सृष्टेः यदा सर्जनं भवेत् दृष्ट्वा अपत्यं जलस्थम् अपत्यं दृष्ट्वा मया सप्ता च सा पुरा पुनश्च सा अनपत्या जाता पुनश्च साधा मच्छापेन पुरा विभो पुनश्च मम शापेन एतात सर्वाधारा सा महाशक्तिः तस्य महाजले बिन्दुरूपेण पतनं जातं तत्पूर्वकालादेव तस्य तं जलस्थं दृष्ट्वा अपत्यं दृष्ट्वा सा शाप युक्ता जाता अतः हे विभो पुनश्च शापेन सा अनपत्या सा राधा पुनः अनपत्या
सन्तानरहिता जाता। तदानीं सा दुर्गा लक्ष्मी सरस्वती इत्यादिरूपेण सा एव राधिका राधा लक्ष्मीरूपेण सरस्वतीरूपेण दुर्गारूपेण समागता वर्तते। चतस्रः परिपूर्णाः ताः प्रसूताश्च सुनिश्चितम्। देव्यः अन्यश्चापि कामिन्यः ताः प्रसूता व्रजेश्वर। हे व्रजेश्वर, इयं चतुर्विधा मूर्तिवत् दुर्गा लक्ष्मी सरस्वती एवं सा राधिका चतस्रः परिपूर्णाः सन्ति। अतः ताः सर्वाः चतस्रः शक्तयः एवं यदि अस्माभिः मन्यते ताः ताः शक्तयः एकरूपाः एव सन्ति। एकस्मादेव सर्वासां शक्तीनां प्रादुर्भावः सञ्जातः वर्तते। अतः तस्याः देव्याः कः देहः वर्तते, का माता वर्तते, कश्च पिता वर्तते, कस्मात् देहः को माता मे पिता का क्वच बान्धवः। ब्रह्मा अचिन्तनम् अकरोत्। यदि ब्रह्मदेवः तस्मिन्नेव जले तस्मिन्नेव जलपद्मे ब्रह्मादि स्थितः वर्तते, सः ब्रह्मदेव विचारयति मनसि, यदि अत्र अहम् अत्र समागता तर्हि मम माता का पिता च कः वर्तते, कश्च बान्धवः। दिव्यं 3,00,000 वर्षञ्च 3,00,000 वर्ष दिव्यं 3,00,000 वर्षपर्यन्तं ब्रह्मदेवेन अर्थात् अनन्तरं 5,00,000 दिव्यवर्षपर्यन्तं ब्रह्मदेवेन तपश्चरणं कृतं, तच्चिन्तनस्मरणं तत्रैव स्थित्वा कृतम्। अतः तस्याः शक्तेः अर्थात् माया शक्तेः मायया प्रति ब्रह्मांडे ब्रह्म विष्णु शिवात्मकाः पुनश्च जगतः सर्जनं जातं। ब्रह्म विष्णु शिवात्मकं जगदिदं जातं। पश्चात् दिक्पालाः 12 एकादश रुद्राः नवग्रहाः अष्टौ वसवः कोटित्रयं तथा ब्राह्मण क्षत्र विक्षुद्रा यक्ष गंधर्व किन्नराः एतेषां सर्वेषां सृष्टिः संजाता। अन्येषां राक्षसानां भूतादीनां च सर्जनं जातं। सप्तसागर संयुक्ता सप्तद्वीपा इयं वसुंधरा जाता। कांचनी भूमि संयुक्ता तमोयुक्तं स्थलं तथा इयं सप्तद्वीपा वसुंधरा। सप्तसागर संयुक्ता इयं जाता। एवं च पातालाः तथा सप्त ब्रह्मांडम् एभिः एव विश्वे विश्वे चंद्र सूर्यौ पुण्यक्षेत्रं च भारतम्। सप्त पातालाः सप्त ब्रह्मांड लोकाः एतादृशं विश्वं सर्वं विद्यते। सर्वमपि जगदिदं चंद्र सूर्यात्मकं पुण्यक्षेत्रं किं वर्तते, इदं भारतम्। तीर्थानि एतानि सर्वत्र गंगादीनि व्रजेश्वर यावन्ति लोमकूपानि महाविष्णु क्रमेण विश्वान्येवैतावन्ति यसंख्यातानि च ध्रुवम्। यानि सर्वाणि तीर्थानि गंगादीनि व्रजेश्वर सन्ति तानि सर्वाणि महाविष्णोः क्रमेण एव तेषामेव स्वरूपं सर्वं विद्यते इति कृत्वा तस्मादुपरि गोलोकः 50 तस्मात् गोलोकः 50 कोटि परियोजितः परियोजनः वर्तते। अतीव रम्य निर्माणः नित्यरूपः मदिच्छया शतशृंगेन शैलेन पुण्यवृंदावनेन शैलेन शतशृंगेन शैलेन पर्वतेन पुण्यवृंदावनेन वृंदावनेन सुरासमण्डलेनापि नद्या विरजया युतः विरजा नाम्नी नद्या तया संयुक्तः अत्र स्थानं दत्तम्। एवं च वेष्टितं वेष्टितैर्गोपैः मन्दिरैः शतकोटिभिः इदं स्थानं शतकोटिभिः मन्दिरैः वेष्टितं वर्तते। अतः ब्रह्माण्डस्य वर्णनम् अत्यन्तं सुचारुरूपेण अत्र प्रदत्तमस्ति। तदनन्तरं क्रीडा सरोवरे रम्ये सुरम्ये रतिमन्दिरैः क्रीडा सरोवरे रम्यैः सुरम्यैः रतिमन्दिरैः अतीव रम्यं रहसि रासयोग्य स्थलान्वितम्। एवं पुष्पान्वितेन मंदेन पवित्रश्च सुगंधिना दासीगणे असंख्यैश्च वृंदावन विनोदिनी सा वृंदावन विनोदिनी सा राधिका। पुष्पान्वितेन मंदेन पवित्र सुगंधिना तत्र क्रीडति राधा सा मम प्राणाधिदेवता। सेयं त्रिधाम शापेन त्रिधाम्नः शापेन पुनश्च वृषभानोः पुत्री भूत्वा अस्मिन् धरामण्डले समागता सा एव राधा श्रीराम शापेन
वृषभानुजा कृतार्थोऽहं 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 न संशयः। वृषभानुजा वृषभानोः पुत्रीरूपेण समागता अस्मिन् धरामण्डले सा राधिका सैव राधिका वर्तते इति कृत्वा अग्रिमे अध्याये वर्णानां चतुर्णां भक्ष्याभक्ष्यविचारः किं भक्षणीयं किं न भक्षणीयं तद्विषये अत्र चिन्तनमस्ति। अयः पात्रे लोहपात्रे पयःपानं दुग्धपानं न करणीयं सिद्धान्नं न भक्षणीयं पृष्ठादिकं मधुगुदं नारिकेलोदकं नारिकेलजलमपि लोहपात्रे न पेयं फलमूलं यत्किञ्चित् अभक्ष्यं मुनिरब्रवीत् लोहपात्रे यत्किञ्चित् वर्तते तत्सर्वम् अभक्षणीयं वर्तते। एवं नारिकेलोदकं कांस्यपात्रे नारिकेलोदकं हरित नारिकेलोदकं ताम्रपात्रे स्थितं मधु न पेयम् ताम्रपात्रस्थं गव्यं गोदुग्धं घृतं दधि नवनीतं तक्रं सर्वं मद्यं घृतं विना घृतमेव पेयम् अन्यत् सर्वं न पेयम्। ताम्रपात्रे पयःपानमुच्छिष्टे घृतभोजनं दुग्धं सलवनं चैव सद्यो गोमांसभक्षणं सलवनं दुग्धं न पेयम्। यदि तत् क्रियते चेत् तर्हि श्रुतेः वचनमस्ति मधुयुक्तं तथा तैलगुडादिकं गुडयुक्तम् आद्रक समन्वितं यद् क्रियते तद् गोमांसवत् त्याज्यमस्ति। अतः एतत् सर्वम् अस्माभिः त्याज्यं। वर्णानां च चतुर्णां चाप्यवीरान्नरस्य भक्षणं तदन्नं च सुरातुल्यं गोमांसाधिकमेव च। वर्णानां चतुर्णां वर्णानां च अपि अवीरान्नरस्य भक्षणं ब्राह्मणाः चतुर्वर्णानां पति पुत्र रहित विधवादीनाम् अन्नभक्षणं न कुर्यात्। एवं च एतत् सर्वं मद्यतुल्यं गोमांसतुल्यं वर्तते दोषपूर्णं वर्तते इति मनुमहाराजः वदति। एवं अविरान्नं च यो भुङ्क्ते ब्राह्मणो ज्ञानदुर्बलः ब्राह्मणः पितृदेवार्चनं तस्य निष्फलं भवति इति मनुमहाराजः अवदत्। पितृदेवाशेषे च भक्ष्यं मांसं दूषितं पंचपर्वसु त्याज्यं सर्वेषां मुनिरब्रवीत्। अष्टमी चतुर्दशी अमावास्या पूर्णिमा सूर्य संक्रांति एतत् सर्वं निश्चितम् अस्ति। अतः पितॄणां देवतानां च उद्देश्येन निवेदितं यत् भक्ष्यमांसं वर्जितं वर्तते। अर्थात् पर्वसु एतादृशेषु पर्वसु एतत् सर्वं न भक्षणीयमिति। अभक्ष्यं ब्राह्मणानां च वैष्णवानां विशेषतः अनिवेद्यं हरेरेव यतीनां ब्रह्मचारिणाम्। अनिवेद्य अर्थात भगवते अनिवेद्य भगवतः समीपे असमर्प्य असमर्पित वस्तूनां तस्माद् वर्जनमाचरेत् इति वल्लभाचार्यस्य वचनमत्र आगच्छति। अनिवेद्यम् अतः यत्किञ्चित् अस्माकं गृहे सिद्धमन्नमस्ति तस्य पूर्वं भगवते निवेदनं तदनन्तरं प्रसादरूपेण अस्माभिः ग्रहणं करणीयम्। विपाकं कर्मणामेव दुष्करं श्रुतिसम्मतम् भक्ष्याभक्ष्यं च कथितं यथा ज्ञानं हे ब्रजेश्वर। विपाकं कर्मणां यद् फलं वर्तते तद् दुष्करं श्रुतिसम्मतं वेदकथनानुसारम् अत्यन्तं दुष्करं वर्तते हे ब्रजराज। किन्तु भवतामग्रे भक्ष्याभक्ष्यस्य ज्ञानं मया वर्णितं तद् कर्मपाकरूपेण कर्मणां फलरूपेण यदहं भवतामग्रे तेषां प्रायश्चित्तानि कथयामि। तीर्थानां सुराणां साहाय्येन नृणां किञ्चित् भवति साहाय्यं कायव्यूहेन प्रायश्चित्तानि चिर्णा निश्चितं मत्पराङ्मुखं न निष्पुनन्ति हेतात सुराकुम्भमिवापगाः। सुराकुम्भं मदिरायाः कुम्भः यदा वर्तते तथैव आपगा अर्थात् नदीनां गंगादि नदीनां जलम यथा पवित्रं भवति किन्तु सुराकुम्भम् इव यदि तज्जलं सूर्या साकं मिलितं भवति तदानीमपि गंगाजलमपि अशुद्धं जायते। कारणं तस्य प्रभावः तस्मिन् जले पतति। शुभाशुभं यत् कर्म विना भोगान्न चक्षय। पुनः अयं श्लोकः समागतः। भोगेन शुद्धिमाप्नोति भोगेन शुद्धिमाप्नोति शुभाशुभं यत् कर्म विना भोगात् न चक्षय। अर्थात कर्मणां फलं भोगं विना नष्टं न भवति।
अतः भोगेन शुद्धिम् आप्नोति, ततः मुक्तिः भवेन्दूणाम्, ततः एव मुक्तिः अस्माकं भवति। अतः न नष्टं दुष्कृतं कर्म सुकृतेन च कर्मणा। पद्यं विशिष्टरूपेण अत्र आगतमस्ति। दुष्कृतं नष्टं न भवति सुकृतेन कर्मणा, दुष्कृतं नष्टं कदापि न भवति। यदि अस्माभिः हिंसादिकं क्रियते एवं गङ्गाद्वारं समीपं गत्वा स्नानादिकं विधाय दक्षिणादिकं दत्त्वा यातकेभ्यः धनं दत्त्वा यत्किम् अस्माभिः विधीयते तत्सर्वं तु दुष्कृतं फलं, दुष्कृतं कर्म, तद् सुकृतेन कर्मणा, पुण्यकर्मणः पुण्यफलम् आगच्छति एव। अतः न नष्टं सुकृतं कर्म कृतेन दुष्कृतेन च। दुष्कृतेन कृतेन सुकृतं कर्म नष्टं न भवति, किन्तु यज्ञेन तपसा व्रतेन अनशनेन तीर्थस्नानेन दानेन जपेन नियमेन वह प्रदक्षिणेन पुराण श्रवणेन उपदेशेन पूजया गुरुदेवयोः पुण्येन पूजनेन स्वधर्माचरणेन अतिथीनां पूजनेन ब्रह्मणां पूजनेन भोजनेन विषय यद्दत्तमपि विप्राय तत्प्राप्तं पूर्णरूपता। एतादृशं कृत्वा प्रायश्चित्तं भवति, किन्तु तस्य दुष्कर्मणः फलं तु भोक्तव्यम् एव भवति। अतः सुकृतस्य कर्मणः फलं सुकृतं शुभं भवति, दुष्कृतस्य फलं दुष्कृतं भवति। अतः दुष्कृतं कृत्वा यदि अस्माभिः पुण्यकर्माणि अधिकानि क्रियन्ते तथापि तेषां कृतानां दुष्कृतानां कर्मणां फलं तु अस्माभिः भोक्तव्यम् एव भवति। यद्दत्तमपि विप्राय तत्प्राप्तं पूर्णरूपतः तद्दानं क्षेत्ररूपं ब्राह्मणः एकेन कर्मणा तात स्वर्गं प्राप्नोति मानवः। किं कर्म? कर्मणा न हि मोक्षं च तदेव मम सेवया। अतः हे तात, अहं यत् कथयामि, एकस्य कर्मणः अनुष्ठानं कृत्वा मानवः स्वर्गलोकं लभते, किन्तु तत् कर्मणः अथवा कस्यापि मोक्षस्य प्राप्तिर्न भवति। अतः किन्तु मम सेवया एव तत्सर्वं प्राप्यते। भगवतः सेवया एव, भगवतः आराधनेनैव तत्सर्वं लभ्यते। स्वर्गं सुकृतेनैव, स्वर्गस्य प्राप्ति सुकृतेन भवति, नरकं दुष्कृतेन भवति, व्याधिः जन्म योनौ च कुत्सिते च ततः श्रुतिः भवति, गोघ्नः य ब्राह्मणानां कामतः उपपातकी भवति, दण्डशूकत्वं सर्पयोनिं गच्छति, गोलोम समवर्षकं सर्पेण भक्षितः तेन ज्वालया गरलस्य च तृषितः व्याधितः निराहार कुशोदरः। यत्किमपि तत्र प्रायश्चित्तार्थं क्रियते तस्य प्रायश्चित्तं कृत्वा तु कृतानां पापकर्मणां क्षयः भवितुम् अर्हति, किन्तु तत् फलमपि किञ्चित् समयानुसारं भोक्तव्यं भवति। अग्रे च भुक्ते भुङ्क्ते पापं स ब्रह्मणो ब्राह्मणश्चेतरोऽपि वा क्रमेणानेन बोध्यं च कामतो कामतोऽपि वा। प्रायश्चित्तं जन्म कर्म व्याधिरेव न संशयः। व्याधिग्रस्तता तथा कर्म एतादृशं शङ्कारहितं नियमः अयम् अत्र प्रदत्तः अस्ति। यः गोहत्याकारी वर्तते सः गवां रोमसङ्ख्यात्मक वर्षतुल्यम् अवश्यं धेनुयोनिषु गच्छति। अर्थात् यादृशं कर्म कृतमस्ति तादृशं फलं तेन भोक्तव्यं वर्तते एव इति। अत्र वर्षाणां शतकं चैव कोटकश्च भवेत् ध्रुवम्, वर्षाणां शतकं चैव सूक्ष्मशस्त्रेण पीडितः, बहूनि बहूनि लक्षणानि दुष्कृतानां कर्मणां दत्तानि वर्तन्ते, तेषां प्रायश्चित्तमपि शीघ्रतया अत्र दत्तमस्ति। अश्वघ्नः गजघ्नः चतुर्वर्णः पातकी वर्षाणां दशकं मुद्रकुण्डं प्रयाति, एतादृशं नरकं गच्छति, एतादृशं पापं कृत्वा कस्मिन् नरके गच्छति तस्य वर्णनं वर्तते। कस्य चौर्यं कृत्वा कस्य दण्डः कीदृशं फलं लभते तस्य लिङ्गमात्रेण अहं भवताम् अग्रे प्रस्तौमि। धान्यापहारी दुःखी च कृपणः सप्तजन्। यदि धान्यापहारी तथा दुःखी भवति वर्षशतं सम्प्राप्य मुच्यते भिया। स्वर्णापहारी सुवर्णस्य चौर्यं करोति स कुष्ठरोगी भवति, पतितः भवति। स्वर्णदान प्रतिग्राही वित्कुण्डं गच्छति।
एवमेव तज्जन्म पातकं भुक्त्वा एतादृशं व्याधिशेषावयुक्तश्च मुच्यते स्वर्णदानतः। स्वर्णस्य चौर्यं करोति सः सुवर्णस्य दानेनैव तस्य मुक्तिर्भवति। एवं च ततो भवति विप्रश्च व्याधियुक्तो नपुंसकः पुनश्च ब्राह्मणो भूत्वा तीर्थपर्यटनेन च क्रमेण शुद्धः भवति। वंशहीनः पातकात् भोजयित्वा विप्रलक्षं पुत्रं च लभते शुचिः पुनश्च क्रोधयुक्तः गर्दभः स्यात् सप्तजन्मसु। मानवः कलहाविष्टः भवति चेत् तर्हि सप्तजन्मसु वायसः भवति। लोहचोरः निर्वंशो भवति। मसीचोरः कोकिलः भवति। शुकः अपि अञ्जनचोरः भवति। निष्ठचोरः कृमिर्भवति। विप्रद्वेषी गुरुद्वेषी शिरसां च कृमिर्भवति। पुंस्थलिं कामिनीं भुक्त्वा रौरवं नरकं गच्छति। आचारहीनः यवनः खञ्जः भवति। अदीक्षितः वंखरश्च दुष्टदर्शी च काणकः भवति। अहंकारी यः भवति चेत् सः कर्णहीनः बधिरः वेदनिन्दकः भवति। वाक्यहर्ता मूकः भवति। हिंसकः केशहीनकः। मिथ्यावादी यः भवति चेत् सः श्मश्रुहीनः। दुर्वाक्यः दन्तहीनः। ग्रन्थापहारी मूर्खः भवति। व्याधियुक्तो भवेत् ध्रुवम् एवं व्याधियुक्तः रोगयुक्तः भवति। अतः ग्रन्थस्य चौर्यं न करणीयम्। अश्वग्राही तच्चोरः लालामूत्रं व्रजेदिति वर्षाणाञ्च शतं स्थित्वा ओटकश्च भवेत् अश्वयोनो गच्छति। गजचोर गजग्राही विट्कुण्डे च सहस्रकम् इत्यादिकं बहु बहु प्रतिपादितमस्ति। कस्य चौर्यं कृत्वा कस्य तत्र किं फलं भवति। हृदयं सुरदाराभं तेषां नास्ति च सादरं सतेषु सज्जन कोऽपि कायस्थो नेतरोचत। तादृशं हृदयमस्ति। हृदयं सुरधाराभं स्त्रीणां को वेद चेष्टितमित्यप्येकं पद्यं श्रीमद्भागवते। सतेषु सज्जन कोऽपि कायस्थो नेतरोचत। अतः सीमापहारी दुष्टश्च भूमिचोरः हिंसकः भूमिदानापहारी च कालसूत्रं व्रजेध्वम्। रक्तवस्त्रापहारी जन्मेकं रक्तकीटकः भवति। यः रक्तवस्त्रस्य अपहरणं करोति चौर्यं वा सः रक्तकीटकः भवति। तिसन्ध्यहीनो विप्रश्च प्रातःशायी च यो नरः संध्याशायी दिवाशायी यज्ञसूत्रापहारक अशुद्धः संध्याकारी च वेद वेदांग निंदक तद्विरुद्ध स्वर्ग मार्ग स्त्री जन्म पतितो द्विजः। यह शूद्रो ब्राह्मणी गामी कुंभिपाके व्रजे ध्रुवम्। अशुद्ध संध्याशायी अस्माकं ब्राह्मणानां कृते ते नियमाः प्रतिपादिताः सन्ति। तिसन्ध्यहीनः विप्रः प्रातःशायी भवति संध्याशायी भवति दिवाशायी भवति यज्ञसूत्रापहारकः उपवितस्य त्यागं करोति यज्ञादिकं सर्वं त्यजति। तद् अशुद्धः भवति। वेद वेदांग निंदकः भवति। सः ब्राह्मणः अशुद्धः भवति। एवं पतितः स्वर्गमार्गा स्त्रीजन्म पतितः भवति। अतः दिवानिशं प्रदग्धः तप्ततैले च दारुणे ततो भवेद् योनिकीटः पुंसलीनां च पातकी। यः पातकी यः पापीयान् भवति सः एतादृशः तप्ततैले दारुणे भयङ्करे अहर्निशं प्रदग्धः भवति। तादृशं दुःखम् अवाप्नोति। अथ च तेषां पापानां तीर्थस्नानेन विप्राणां दानेन भोजनेन नारायणस्य सेवया अर्चनेन विप्रजातिश्च कर्मणा अतिरिक्तेन तपसा पंडितः ब्राह्मणः वैष्णवः जितेन्द्रियः भवति। तीर्थाः कुर्वन्ति तीर्थानि जीवन्मुक्तश्च वैष्णवः। तीर्थानि गत्वा सन्तः तीर्थानि तीर्थी कुर्वन्ति सन्तः जीवन्मुक्ताश्च वैष्णवाः स्वपुंसां च सहस्रं च पुनन्ति च श्रुतौ श्रुतम्। एते सर्वेपि सन्तः अस्मान् पावयन्ति इत्यपि वर्णितमस्ति। ततो भवति म्लेच्छः चाण्डाल सप्तजन्मसु व्याधियुक्तस्ततः शूद्रो ब्राह्मणश्च सुजन्मतः। शिवद्वेषी कुक्कुटः स्यात् केवलः सप्तजन्मसु। शिवस्य द्वेषं करोति स कुक्कुटः भवति। एवं देवपूजार्थकः भवति इत्यादिकं प्रतिपादितमस्ति। अन्येषामपि चौराणाम् अपहरणकर्तॄणां पश्चात् किं किं फलं भवति तद्विषये बहु बहु प्रतिपादितमस्ति।
किंतु अग्रे ततः शूद्रो भवेद विप्रो भोगेन कर्मणस्तथा शास्त्रज्ञाजात दैवज्ञो मिथ्या वदति लोकता। अनेक जन्म तपसा भारते ब्राह्मणो भवेत्। अनेक जन्मनां तपसां फलरूपेण ब्राह्मणः ब्राह्मणस्य जन्म अस्मिन् भारते गृह्णाति। भारताजीरे जन्म ग्रहणं तु बहु पुण्यं कृतं स्यात् स एव आगच्छति। अग्रिमे अध्याये केदारकन्यायाः वर्णनं। केदारकन्या सा वृन्दा वर्तते। केदार भूपति कस्य वंशे तस्जन्म व्याख्यातुम् अर्हति। सा सा केदारकन्या का अर्थात् सा केदारकन्या वृन्दा वर्तते। अतः सा वृन्दा जन्मग्रहणं कृत्वा एकदा सूपकारश्च तमुवाच नृपेश्वरं विप्राणां भोजनाय एव 10 लक्षमुपस्थितं भुञ्जते ब्राह्मणाद्य वृक्षमन्नं वद प्रभो कुर्वन्तु भक्षणं ते विप्राः सुपादिना नृप। अतः सा वृन्दा जाता वर्तते। केदारकन्या रूपेण तस्याः जन्म अभवत्। तपसा वरयामास मां वरं च वरं वरं ब्रह्मा ददो वरं तस्यै पश्चात् कृष्णं लभिष्यसि। तदनन्तरं पतिरूपेण वरदानं दत्तं तपसा मां वरं वरय। पतिरूपेण सा याचनां करोति ब्रह्मण अग्रे। तदानीं पतिरूपेण अर्थात् भगवान् कृष्णः पतिरूपेण प्राप्यते। तत् एकदा नदीतीरे वसन्ते संस्कृता सती सा वृन्दा भगवतः श्रीकृष्णस्य प्राप्त्यर्थं बहु तपश्चर्यां कृतवती। पूजां गृहीत्वा मुदित सादरं तामुवाच हा विप्रोऽपि च भगवान् प्रज्वलन् ब्रह्म तेजसा कामुकीनां च काम्यं च सतीनां दुष्करं तत्। सा वृंदा कथयति हे विप्र वर्य अहम केदारकन्या अर्थादम केदार नृपस्य कन्या मम नाम वृंदा वर्तते। अहम भगवतः श्रीकृष्णस्य पतिरूपेण प्राप्तुम् इच्छां करोमि। यदि भवान् इप्सितं वरं मह्यं दास्यति चेत् तदानीं तत्कृपया मह्यं दीयताम्। असमर्थोऽसि चेत् गच्छ किं ते प्रश्नेन ब्राह्मण। यदि यदि एतेषां प्रश्नानां यदि उत्तरं वा प्रयोजनं न ज्ञायते तर्हि गच्छ। निरीहम् अवितर्क्यं च परमात्मानमीश्वरम् धर्मः कथयति का क्षमा तं पतिं कर्तुं विना लक्ष्मीं सरस्वतीं। लक्ष्मीं विना लक्ष्मीं विना सरस्वतीं विना तं पतिं कर्तुं का समर्थावति। चतुर्भुजस्य द्वे भार्ये हरिर्वैकुण्ठशायिनः वैकुण्ठशायिनः भगवतः नारायणस्य द्वे भार्ये स्तः गोलोके द्विभुजस्यापि श्रीवंशी वदनस्य च किशोर गोपवेशस्य परिपूर्ण तमस्तस्य भार्या स्वयं राधा वर्तते। एवं च वृंदा महालक्ष्मी परात्परा ब्रह्मस्वरूपा सा परमात्मानं ईश्वरं भजते सततं शान्तम् एका राधा द्वितीया महालक्ष्मी वर्तते। श्रीकृष्णस्य द्विधा रूपः द्विभुजः चतुर्भुजश्च वैकुण्ठे गोलोके द्विभुजः स्वयं। यावत् जीवन पर्यन्तं सेवन्ते सनकादयः कल्पानां कोटिकोटिं च तन्न साध्यश्च यो विभुः। सहस्रवक्त्रः शेषः सेवते च जपन् सदा दिवानिशम् अहर्निशं भक्त्या कल्पकोटि शतं शतं चतुर्भिः वक्त्रैः स्तोति नित्यं सनातनं। वेदे अनिर्वचनीयः वेदानां जनकः विधिः ब्रह्मा विधाता फलदाता सर्वसंपदां दाता तन्न साध्यो हि भगवान् काल कालांतवागमनः। अतः सः भगवन्तं स्तोति संहारकर्ता जगतां कलया रुद्र रूपतः स्तोति भगवन्तं। भगवान् सर्वदेवेषु ज्ञानीनां च गुरोर्गुरुः सिद्धेन्द्रेषु च देवेन्द्रे योगीन्द्रे ज्ञानीनां गुरोः। अग्रे गत्वा एतस्याः तुलसी स्वरूपायाः वृन्दायाः चरितम् अत्र अस्मिन् अध्याये प्रदत्तं वर्तते। वृन्दा कथयति धैर्यं कुरु महाभाग श्रेष्ठो जातिषु ब्राह्मणः ब्राह्मणानां तपोमूलं सत्यं वेद व्रतं विनाश बीजं मोहेन बहु बहु वर्णितमस्ति वृन्दायाः विषये। सा वृन्दा समस्त वृंदे मद भक्ते जन्म मृत्यु जरा हरे धर्मं जीवय मद भक्तं रक्ष धर्मं पतिव्रते। हे पतिव्रते त्वं धर्मं रक्ष धर्म रक्षार्थमेव तव समीपे तव अत्र अस्मिन् जगति आगमनं जातमस्ति।
तादृशं बहुवर्णितमस्ति। वृंदा पश्चात कथयति वृंदायाः स्तुतिः वर्तते अहं देवा न जानामि धर्मं ब्राह्मण रूपिणम् इत्यादिकमस्ति। अग्रे च गत्वा भगवतः कुलहादि ऋषीणाम् आगमनं भवति 87तमे अध्याये। एतस्मादनन्तरं शरीरे प्राकृते तां दृष्ट्वा एव सर्वेषां देवानां सर्वेषां कल्याणार्थं नन्दराजस्य कृष्णद्वारा प्रकृत्या स्तवनं दुर्गायाः स्तवनं वर्तते। तत्र हरिणा प्रेरितोऽहं त्वां वदामि सुरेश्वर मत्यलक्ष्मी च क्षीरोदे कामिनी इत्यादि कृत्वं दयां त्वं निद्रां चेति स्तवनं दुर्गास्तवनं विद्यते। अन्ते च 89तमे अध्याये नन्दराजस्य भगवतः श्रीकृष्णस्य समीपे वार्तालापः भवति। अतः तादृशं वर्णितमस्ति। नन्दजी नन्दराय कथयति युगानां चतुर्युगानां च यं यं धर्मं सनातनं क्रमेण कृष्ण विस्तीर्णं कृत्वा मां कथय प्रभो। युगस्य अन्ते चतुर्णां युगानां यः धर्म अस्ति सनातन धर्मः तस्य निरूपणं कृपया संक्षेपेण क्रियताम्। अतः एतादृशं वर्णनमस्ति। समयस्य अभावात् संक्षेपेण भवताम् अग्रे प्रस्तुतमस्ति। किन्तु एतस्य तु विस्तार ब्रह्मवैवर्त पुराणे चतुर्दिवसेषु अस्माकं कार्यशाला भविष्यति तदानीमेव एतेषाम् अवशिष्टप्रश्नानाम् अवशिष्ट अस्माकं मनसि स्थितानां भावानां परिपूर्तिः भगवान् स्वयमेव तां परिपूर्तिं करिष्यति। अत्र समुपस्थितानां सर्वेषां चरणारविन्देषु हृदयारविन्दे भगवन्तं विराजमानं भगवन्तं श्रीपरमेश्वरं राधासहितं श्रीपरमेश्वरं प्रणम्य पुनश्च सर्वान् विदुषः प्रणम्य अनया वाचा विरम्यते मया। ओम नमः सर्वेभ्यः। जय श्री कृष्ण।